ॐ श्रीगुरुभ्यो नमः हरि ओम् अस्य श्रीब्रह्मपादस्तोत्रस्य कण्डुऋषिः अनुष्टुप् छन्दः सोमो देवता पूजाधिकारसिद्ध्यर्थे जपे विनियोगः प्रचेतस ऊचुः ब्रह्मपारं मुने श्रोतुमिच्छामः परमंस्तवम् जपता कण्डुना देवो येनाराध्यत केशवः सोम उवाच पारं परं विष्णुरनन्तपारः परः पराणमपि पारपारः स ब्रह्मपारः परपारभूतः परे परेभ्यः परमार्थरूपी स कारणं कारणतस्ततोऽपि तस्यापि हेतुः परहेतुहेतुः कार्येषु चैवं स हि कर्म कर्तुरूपैरशेषैरवतीह सर्वम् ब्रह्म प्रभुर्ब्रह्म स सर्वभूतो ब्रह्म प्रजानापतिरच्युतोऽसौ ब्रह्माव्ययम् नित्यमजम् स विष्णुरपक्षयाज्यैरखिलैरसङ्गी ब्रह्माक्षरमजम् नित्यम् यथासौ पुरुषोत्तमः स धारागादयो दोषाः प्रयान्तु प्रशमम् मम य एतद्ब्रह्म पाराख्यम् संस्तवम् परमम् पठन् अवाप परमाम् सिद्धिम् स समाराध्य केशवम् इति श्रीविष्णुपुराणे ब्रह्मपारस्तोत्रम् सम्पूर्णम्।